ऋणग्रस्तनराणा तु ऋणमुक्ति कथं भवेत्। ब्रह्मोवाच वक्ष्यहं सर्वलोकानां हितार्थं हितकामदम् अस्य श्रीअङ्गारकस्तोत्रमहामन्त्रस्य गौतम ऋषि अनुष्टुप्छन्दः अङ्गारकदेवता मम ऋणविमोचनार्थे जपे विनियोगः। रक्तमाल्याम्बरधर शूलशक्तिगदाधर चतुर्भुजो मेषगतो वरदश्च धरासुतः। अथ स्तोत्रम् मङ्गलो भूमिपुत्रस्तृणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकर्मावबोधकः लोहितो लोहितांगश्च सामगायी कृपाकरः धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः अंगारकयमश्चैव सर्वरोगापहारकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः भूतिदो ग्रहपूज्यश्च वक्त्रो रक्तवपुः प्रभुः। एतानि कुजनामानि यो नित्यं प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोति संशयम्। रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हरि सर्वदा। ऋणरेखा प्रकर्तव्याः दाहङ्गारैस्ततकृतः 27 नामानि पठित्वा तु तदन्तिके ताश्च प्रमार्जयेत् पश्चाद्वापादेन संस्पृशन्। एवं कृत्वा न सन्देहो ऋणहीनो धनी भवेत्। भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति येनार्जिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती। शत्रवश्च हता ये भौमेन महितात्मना सप्रियता तु भौमोऽद्यतुष्टो भूयात् सदा मम। मङ्गलो भूमिपुत्रस्तृणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकर्मावबोधकः लोहितो लोहितांगश्च सामगायी कृपाकरः धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः अंगारकयमश्चैव सर्वरोगापहारकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः भूतिदो ग्रहपूज्यश्च वक्त्रो रक्तवपुः प्रभुः। एतानि कुजनामानि यो नित्यं प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोति संशयम्। रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हरि सर्वदा। ऋणरेखा प्रकर्तव्याः दाहङ्गारैस्ततकृतः 27 नामानि पठित्वा तु तदन्तिके
ताश्च प्रमार्जयेत् पश्चाद्वापादेन संस्पृशन् एवं कृत्वा न सन्देहो ऋणहीनो धनी भवेत् भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति येनार्जिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती शत्रुश्च हता ये भौमेन महितात्मना सप्रियता तु भौमोऽद्य तुष्टो भूयात् सदा मम मङ्गला भूमिपुत्रः ऋणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकर्मावबोधकः लोहितो लोहितांगश्च सामगायी कृपाकरः धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः अंगारकुयमश्चैव सर्वरोगापहारकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः भूतिदो ग्रहपूजश्च वक्त्रो रक्तवपुः प्रभुः एतानि कुजनामानि यो नित्यं प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोति संशयम् रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हरि सर्वदा ऋणरेखा प्रकर्तव्याः दाहङ्गारैस्तदकृतः 27 नामानि पठित्वा तु तदन्तिके ताश्च प्रमार्जयेत् पश्चाद्वापादेन संस्पृशन् एवं कृत्वा न सन्देहो ऋणहीनो धनी भवेत् भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति येनार्जिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती शत्रुश्च हता ये भौमेन महितात्मना सप्रियता तु भौमोऽद्य तुष्टो भूयात् सदा मम मङ्गला भूमिपुत्रः ऋणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकर्मावबोधकः लोहितो लोहितांगश्च सामगायी कृपाकरः धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः अंगारकुयमश्चैव सर्वरोगापहारकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः भूतिदो ग्रहपूजश्च वक्त्रो रक्तवपुः प्रभुः एतानि कुजनामानि यो नित्यं प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोति संशयम् रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हरि सर्वदा ऋणरेखा प्रकर्तव्याः दाहङ्गारैस्तदकृतः 27 नामानि पठित्वा तु तदन्तिके ताश्च प्रमार्जयेत् पश्चाद्वापादेन संस्पृशन् एवं कृत्वा न सन्देहो ऋणहीनो धनी भवेत् भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति येनार्जिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती शत्रुश्च हता ये भौमेन महितात्मना सप्रियता तु भौमोऽद्य तुष्टो भूयात् सदा मम मङ्गला भूमिपुत्रः ऋणहर्ता धनप्रदः स्थिरासनो महाकाय
सर्वकर्मावबोधकः लोहितो लोहितांगश्च सामगायी कृपाकरः धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः भूतिदोग्रहपूज्यश्च वक्त्रो रक्तवपुः प्रभुः एतानि कुजनामानि यो नित्यं प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोति संशयम् रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हरि सर्वदा ऋणरेखा प्रकर्तव्याः दाहङ्गारैस्ततः कृतः 27 नामानि पठित्वा तु तदन्तिके ताश्च प्रमार्जयेत् पश्चाद्वापादेन संस्पृशन् एवं कृत्वा न सन्देहो ऋणहीनो धनी भवेत् भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति येनार्जिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती शत्रवश्च हताये भौमेन महितात्मना सप्रियता तु भौमोऽद्यतुष्टो भूयात् सदा मम मङ्गला भूमिपुत्रश्रुणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकर्मावबोधकः लोहितो लोहितांगश्च सामगायी कृपाकरः धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः भूतिदोग्रहपूज्यश्च वक्त्रो रक्तवपुः प्रभुः एतानि कुजनामानि यो नित्यं प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोति संशयम् रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हरि सर्वदा ऋणरेखा प्रकर्तव्याः दाहङ्गारैस्ततः कृतः 27 नामानि पठित्वा तु तदन्तिके ताश्च प्रमार्जयेत् पश्चाद्वापादेन संस्पृशन् एवं कृत्वा न सन्देहो ऋणहीनो धनी भवेत् भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति येनार्जिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती शत्रवश्च हताये भौमेन महितात्मना सप्रियता तु भौमोऽद्यतुष्टो भूयात् सदा मम मङ्गला भूमिपुत्रश्रुणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकर्मावबोधकः लोहितो लोहितांगश्च सामगायी कृपाकरः धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः भूतिदोग्रहपूज्यश्च वक्त्रो रक्तवपुः प्रभुः एतानि कुजनामानि यो नित्यं प्रयतः पठेत्
ऋणं न जायते तस्य धनं प्राप्नोति संशयम् रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हरि सर्वदा ऋणरेखा प्रकर्तव्याः दाहङ्गारैस्ततः कृतः 27 नामानि पठित्वा तु तदन्तिके ताश्च प्रमार्जयेत् पश्चाद्वापादेन संस्पृशन् एवं कृत्वा न सन्देहो ऋणहीनो धनी भवेत् भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति येनार्जिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती शत्रवश्च हता ये भौमेन महितात्मना सप्रियता तु भौमोऽद्यतुष्टो भूयात् सदा मम मूलमन्त्रः अंगारकमहिपुत्र भगवन् भक्तवत्सल नमोऽस्तु ते ममाशेष ऋणमाशु विमोचय भूमिपुत्र महातेज स्वेदो तव पिनाकिनः ऋणार्तास्त्वां प्रपन्नोऽस्मि गृहाणाद्यं नमोऽस्तु ते इति ऋणविमोचन अंगारकस्तोत्रम्।